शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वामाराध्याम् हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुभ्यैनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीम् पुरानारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वा नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननदा परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशम् सृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयाम् भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम्। महीं मूलाधारे कमपि मणिपूरे हुतवहम् स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम् सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः। अवाप्य स्वां भूमिम् भुजगनिभमध्युष्टवलयम् स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणि। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः। चतुश्चत्वारिंशत् वसुदलकलाश्रत्रिवलयत्रिरेखाभिः सार्धम् तव शरणकोणाः परिणताः। त्वदीयं सौन्दर्यम्
तुहिनगिरिकन्ये तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकौत्सुक्यात् अमरललना यान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीम्। नरं वर्षीयांसं नयनविरसं नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतशः। गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात् त्रुट्यत्काञ्च्यो विगलितदुकूला युवतयः। क्षितौ 55 द्विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले। दिवि 30 मनसि च 64 ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम्। शरज्योत्स्ना शुद्धाम् शशियुतजटाजूटमकुटाम् वरत्रासत्राणस्फटिकघटिका पुस्तककराम्। सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणाः फणितयः। कवीन्द्राणां चेतः कमलवनबालातपरुचिम् भजन्ते ये सन्तः कतिचिदरुणामेव भवतीम्। विरिञ्चि प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममी। सवित्रीभिर्वाचाम् शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वाम् सह जननि सञ्चिन्तयति यः। सकर्ता काव्यानाम् भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः। तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमनिमग्नां स्मरति यः। भवन्त्यस्यत्रस्य त्वनहरिणशालीननयनाः सहोवर्ष्यावर्ष्याः कति न गीर्वाणगणिकाः। मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम्। ससद्यः संक्षोभम् नयति वनिता इत्यतिलघु त्रिलोकीमप्याशुभ्रमयति रवीन्दुस्तनयुगाम्। किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः। ससर्पाणां दर्पम् शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया।